व्याख्या मुद्रां करसरसजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषदैरंशभिप्लावयन्माम् आविर्भूयात् तनघमहिमा मानसे भागधीशा कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सुहृदयः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य पाठः प्रचलति। अद्य इतो मनुष्यजातेः पूर्वतः संहित सबलक्षण वामादेश कद्रुकमंडलोश छंदसी आदि सूत्राणां विषये व्याख्यानं भवति। तत्रादौ इतो मनुष्य जाते इति सूत्रं यस्य काशिका ग्रंथे विचारः भवति। इकारान्तात् प्रातिपदिकात् मनुष्य जाति वाचिनः स्त्रियां गीष प्रत्ययः भवति एवं भूतः शब्दः यह इकारान्तः वर्तते तथा भूतात् प्रातिपदिकात् मनुष्य जाति वाचिनः स्त्री देत्ते तत्र गीष प्रत्ययः भवति यथा अत्र अवन्ति शब्दः कुन्ति शब्दः दाक्षि शब्दः पुलाक्षि शब्दः इत्येते शब्दाः वर्तन्ते। तत्र किमस्ति अवन्ति इत्यत्र कुन्ति इत्यत्र अवन्ति कुन्ति शब्दाभ्याम् अत्र अपत्यर्थे वृद्धेत् कोशलाध्याध्यायं इति सूत्रात् अत्र यं इति प्रत्ययः भवति तस्य स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण लुक् प्रत्ययः भवति तेन इकारान्तः अत्र अवन्ति शब्दः कुन्ति शब्दः तिष्ठति। दाक्षिशब्दः अत्र अतैव सूत्रेण अत्र इञ प्रत्ययान्त एव प्लाक्षिशब्दोऽपि इञ प्रत्ययान्त एवम् एतेषां शब्दानां स्वरूपं वर्तते। इकारान्तात् स्त्रियां वर्तमानत्वात् अनेन गीष प्रत्यय कृते सति अत्र अवन्ति शब्दः कुन्ति शब्दः दाक्षि शब्दः इति शब्दः सिद्ध्यन्ते। अत्र इकारान्तः इति शब्दः भवति इति किमर्थं कथितमस्ति तद्विषये उच्यते। विट् दरत् विट् इति शब्दः दरत् इति शब्दः इकारान्तः नास्ति यद्यपि एतौ शब्दौ स्त्रियं कथयतः तथापि अत्र न भवति एवम् इकारान्तो भी वर्तते स्त्रियामपि वर्तते किन्तु मनुष्यवाची नास्ति तदा तदापि न भवति इति प्रत्ययः यथा तित्रि इति शब्दः। अतः अत्र कश्चन प्रत्ययः भवति। अत्र जाति इति ग्रहणस्य कावश्यकता यतोहि इतः पूर्वं यत् सूत्रं वर्तते जातिरस्त्रिविषयात् एव उपधात् तत्र जातिशब्दस्य अत्रापि अनुवृत्तिः स्यात् अत्र जातिग्रहणं व्यर्थम् इति विषये उच्यते। जाते इति वर्तमाने पुनर्जातिग्रहणं यो पदादपि यथा स्यात्
यतो हि जातेर स्त्री विषया द्वयोपधातु इति सूत्रम्। यह यो यकारूप यह अकार यकारोपधा नास्ति तथा भूतः जातो वर्तमानः स्त्रियां कथयतः शब्दादेव तत्र ईश प्रत्ययः भवति। अत्र जाति पुनः कथनात् अत्र योपधातव्य भवति तेन औदमेयः इति शब्दः औदमेयी इति शब्दः भवति। तत्र उदकं मेयस्य इति उदमेयः उदकस्योदः संज्ञायाम् इत्यनेन उद्भावः। अत्र उदमे इति शब्दात् उदमेयस्य अपत्यं पुमान् इति विषये अत्र अत ईद सूत्रेण ई प्रत्येक प्रेषति औदमेयी इति कारणतः शब्दः भवति। अनेन इतो मनुष्य जाते इति सूत्रेण अत्र ईश प्रत्यय कृते सति औदमेयी इति सिद्ध्यति। उपसंख्यानम अजात्यर्थम् अत्र इयं यत् उपसंख्यानं वर्तते तत्र अजात्यर्थम् यतः सौतंगमी मौनचित्ती सुतंगमादिभ्यां चतुरर्थिकः इयं न जाति। अत्र सुतंगम इति शब्दः मुनिचित्त इति शब्दः सुतंगमे निर्वृत्तम् मुनिचित्तेन निर्वृत्तम् इत्यर्थे अत्र इय प्रत्ययः भवति ते निवृत्तम् इति सूत्र विषये। तादृश इय प्रत्ययान्तः अत्र सौतंगम इति शब्दः मौनचित्त इति शब्दः अत्र इय प्रत्यय कृते सति। अनन्तरम् अत्र किं भवति यत् यः एवं भूतः ये प्रत्ययान्तः भवतु नाम जात्यर्थे नास्ति तथापि अनेन वार्तिकेन तत्र ङीष प्रत्यय कृते सति सौतङ्गमी मौनचित्ति इति शब्दयोः सिद्धिर्भवति। एवम् अत्र काशिकायाम् एतस्मिन् सूत्रे विचारः वर्तते। भाष्यग्रन्थे कीदृशः विचारः तत्रोच्यते। भाष्यकारः कथयति जातेरिति वर्तमाने पुनः जातिग्रहणं किमर्थम् इति प्रश्नः। अयोपधात् इति वर्तते योपधात् यथा स्यात् औदमेयी इति प्रयोगः दत्तः यस्मिन् विषये तत्र काशिकाग्रन्थस्य व्याख्यानसमये विचारः अस्माभिः विहितः। एवम् इतो मनुष्यजाते इय उपसंख्यानम् इति उक्तं वर्तते यत् इकारान्तः यः मनुष्यजातिवाचः वाचि शब्दः वर्तते तत्र इय प्रत्ययस्यापि उपसंख्यानं कर्तव्यम्। अर्थात् यः इय प्रत्ययान्तः एवं भूतः वर्तते तत्रापि यथा स्यात् तेन सौतङ्गमी मौनचित्ति यथा पूर्वमेव उक्तं वर्तते सुतङ्गमे निर्वृत्तं मुनिचित्तेन निर्वृत्तम् इति विषये तेन निवृत्तम् इति विषये अत्र इय प्रत्ययान्तः सतौ सौतङ्गमि शब्दः मौनिचित्ति इति शब्दः इतो मनुष्यजातेन यौ उपसंख्यानम् इति वार्तिकेन अत्र ङीषु प्रत्यये कृते सति एतत्सिद्ध्यम्। एवं तत्र उक्तमस्ति। अग्रे सूत्रं वर्तते ऊङ्गुतः। ऊङ्गुतः इति सूत्रम् अत्र स्त्रियां वर्तमानात् प्रातिपदिकात् अत्र जातिवाचिनः प्रातिपदिकात् ऊङ् प्रत्ययस्य विचारः करोति। यतो हि अत्र इतो मनुष्यजाते इति सूत्रेण मनुष्यजाते इत्यस्य अनुवर्तनं भवति तेन उकारान्तात् मनुष्यजातिवाचिनः प्रातिपदिकात् स्त्रियाम् ऊङ् प्रत्ययः भवति। प्रायः यत्रापि ऊङ् प्रत्ययः ते सर्वेपि शब्दाः ह्रस्व उकारान्तः भवन्ति। तत्र कुरुशब्दः पुरुषशब्दः यथा पूर्वमेव उक्तं पुरुणादिभ्यो ण्यः इति सूत्राणि तत्र ण्यः प्रत्ययः भवति। तस्य तत्र स्त्रिया भवन्ति कुद्य कुरुभ्यश्च इति सूत्रेण
लुक् प्रत्यय होती केवल कुरुति शब्द अवशिष्ट होती तेन मनुष्यजातिवाचि उकारांता कुरु शब्द कुरु प्रातिपदिका तत्र उं प्रत्यय होती तेन कुरु ऊ इत्यवस्थायां सवर्ण दीर्घ सति कुरुः कुरु इति भवति अत्र स्वाधिकारी कृते सति कुरुः इति एवं ब्रह्मबंधु इति शब्दः ब्रह्मबंधु इति शब्दः तथैव स्त्रियां यदा भवति तदा अत्रापि उं प्रत्यय कृते सति ब्रह्मबंधु इति एवं वीरबंधुः इति अनयोः शब्दयोः तत्र विचारः वर्तते अग्रे तत्र उच्यते ङकारः नोङ् धातुः इति विशेषणार्थः अत्र उङ् इति ङकारः यः अनुबन्धः कृतः वर्तते तस्य किं तात्पर्यं किं वा प्रयोजनं वर्तते तदा उच्यते नोङ् धातुः उङ् इत्यत्र ङकारस्य विशेषणार्थम् अत्र ङकारः अत्र विशेषणार्थः उक्तः वर्तते अग्रे तत्र प्रश्नः भवति यतो यत्र कुरु इति वर्तते उङ् इति प्रत्ययः तर्हि उङ् इत्यस्य कृते उङ् इत्यपि स्यात् यतो हि कारान्तात् विधीयते सवर्णदीर्घकृते तत् कृते सति तत् दीर्घत्वं स्यादेव पुनः तत् दीर्घोच्चारणं किमर्थम् इति प्रश्नः तदा उच्यते दीर्घोच्चारणं कपः बाधनार्थं ह्रस्वस्य पिति कृते तुक् इति सूत्रेण तुगागमः न स्यात् एतदर्थं दीर्घोच्चारणं वर्तते अयोपधात् इत्येतत् अत्रापेक्षते अयोपधात् जातेर विषयात् देवपधात् इति सूत्रेण इति सूत्रात् अयोपधात् इत्यस्य अनुवृत्तिर्भवति तेन यः योपधः वर्तते तस्मात् ऊ प्रत्ययः न भवति यथा अध्वर्युर्ब्राह्मणी इति वर्तते अत्र न भवति अप्राणिजाते अप्राणिजातेश्चारजवादीनां मिति वक्तव्यम् इति वार्तिकमस्ति अप्राणिजातिविषये तत्र अत्र अरज्वादीनां प्रतिषेधः अर्थात् रज्जुविषये न भवति यथा अलाभुः करकन्धुः अत्र तु भवति अत्र प्रत्ययः भवति अनेन सूत्रे किन्तु यः अप्राणिवाचि भवति कृकवाकु तत्र न भवति एवम् अरज्ज्वादीनाम् अर्थात् रज्जुहनु इत्यादि शब्दानामपि तत्र शब्देभ्यः अपि तत्र ऊ प्रत्ययः न भवति रज्जुः हनुः इत्येव सिद्ध्यते इत्थम् अत्र सूत्रे काशिकाग्रन्थकारेण व्याख्या विहिता वर्तते अत्र भाष्यकारः व्याख्याति एतत् सूत्रं सः कथयति पूर्वम् अयमेव प्रश्नः भवति ऊङ् इत्यत्र ङकारविषय ङकारानुबन्धविषये किमर्थः ङकारः उत्तरं तदेव विशेषणार्थः क्व विशेषणेन विशेषणार्थेन अर्थः णोङ् धातोः इति णो धातोरिति च माने यवाग्वा यवाग्वै इत्यत्रापि प्रसज्ये अत एव अत्र यवागु इत्यत्र ग्रहणं न स्यात् एतदर्थम् अत्र ऊङ् इति ङकारः विशेषणार्थः कथितः वर्तते येन तु णोङ् धातोः इत्यत्र ऊकारेण ऊङ्गः एव ग्रहणं स्यात् अन्यस्य ग्रहणं न स्यात् इत्यर्थः एवमेव तत्र अग्रे भाष्यकारः कथयति अथ दीर्घोच्चारणं किमर्थम् अथ दीर्घोच्चारणं यद्वर्तते तस्य किं प्रयोजनं वर्तते न ऊङ्गुतः इत्येवोच्येत् अर्थात् ह्रस्व उकार उकारः तत्र कथितः स्यात् तत्र प्रश्नः भवति कारूपसिद्धिः स्यात् ब्रह्मबन्धुः वीरबन्धुः इति सवर्णदीर्घत्वेन सिद्धं सवर्णदीर्घत्वेन सिद्ध्यति उच्यते न सिद्ध्यति गोस्त्रियोरुपसर्जन इति ह्रस्वत्वं प्रसज्यते गोस्त्रियोपसर्जनस्य सूत्रेण अत्र ह्रस्वस्य इह च ब्रह्मबन्धुच्छत्रं ब्रह्मबन्धुच्छत्रं षत्तुकोरसिद्ध्य इत्येत एकादेशस्य असिद्धत्वात् अत्र नित्यः तुक् प्रसज्यते अतः तुगागमस्य स्थितिः स्यात्
अतः तत्र उच्यते, यदा उच्यते अत्र अन्तादिवच्यति सूत्रेण तत्र ऊवत्व इति भावात् तस्य ह्रस्वत्वं न स्यात्। ऊवत्वम् अर्थात् तत्र उत्सर्जनत्वं न स्यात्। तदा उच्यते उभयता आश्रयणे नान्तादिवत्, अर्थात् उभयता आश्रयणे अन्तादिवद्भावः न भवति। यदपुच्यते ब्रह्मबन्धुच्छत्रं ब्रह्मतुच्छत्रं शतकुरसिद्ध्या इत्येकादेशस्य असिद्धत्वात् नित्यः तु प्रसज्येति इति, तर्हि पदान्तपदाद्योरेकादेशः असिद्धः इति नियमः वर्तते। पदान्तपदाद्योरेकादेशः असिद्धः, न चैष पदान्तपदाद्योरेकादेशः, अर्थात् पदान्तपदाद्योरेकादेशः एव असिद्धः भवति, न चैष पदान्तपदाद्योरेकादेशः। यदपुच्यते च ब्रह्मबन्धुः वीरबन्धुः इति नैतस्य इति कप्रसज्ये इति, तु नद्यन्तानां यो विभ्रीरित्येवं तत् सुरसुम न चैष नद्यन्तानां बहुव्रीः। अतः अत्र अयमपि दोषः नास्ति। यदा उच्यते शेषलक्षणस्तरी कप्राप्नोति, शेषाद्विभाषा इति सूत्रेण, तस्मात् दीर्घोच्चारणं कर्तव्यम्। अतः दीर्घोच्चारणम् अत्र आवश्यकं वर्तते। तदर्थम् अत्र शेषाद्विभाषा इति सूत्रेण अत्र कप न भवेत्, एतदर्थम् अत्र आवश्यकं वर्तते। अग्रे तत्र वार्तिकं भवति एतस्मिन् सूत्रे। ऊङ् प्रकरणे अप्राणिजातेश्चारज्वादीनाम्, ऊङ् प्रकरणे अप्राणिजातिवाचिनः ये शब्दाः वर्तन्ते तेषु तत्र रजुभिन्नानामेव ग्रहणं भवति। रज्ज्वादीनां प्रतिषेधः अरज्ज्वादीनां प्रतिषेधः यथा किं यथा अलापशब्दः कर्कन्दुशब्दः एते रज्ज्वादिगण पठिताः न सन्ति, अतः एतेभ्यः अत्र ऊङ् प्रत्ययः भवति। अप्राणिजातिरिति किम् अर्थं? कृकवाक्, अत्र कृकवाक् इति शब्दः प्राणिजातिवाचि वर्तते, अतः अत्र न भवति। अरज्ज्वादीनाम् इति किमर्थं? रज्जुः हि अनुः, अत्र न भवेत् प्रत्ययः तथा कथितं वर्तते। एवम् एतस्मिन् सूत्रे विचारः भवति। अग्रे तत्र सूत्रं वर्तते संहितसफलक्षणवामादेश्च, संहितसफलक्षणवामादेश्च इति सूत्रविषये कैयटः प्रतिपादयति संहित शफ लक्षण वाम इत्येवम् आदेः प्रातिपदिकात् ऊ प्रत्ययः भवति। ऊरु इति उत्तरपदात्, ऊरु इति उत्तरपदात् प्रातिपदिकात् स्त्रियाम् ऊ प्रत्ययः भवति, अर्थात् एवं भूतः शब्दः प्रातिपदिकं वर्तते यत्र पूर्वशब्दः अर्थात् पूर्वपदं संहित शफ लक्षण वाम इत्यादयः स्युः, उत्तरपदत्वेन ऊरु इति शब्दः स्यात्। तत्र स्त्रियां वृत्तमानात् तादृशशब्दात् तत्र ऊ प्रत्ययः भवति। अत्र एवं ध्येयम्, अत्र उपमार्थः न गृहीतः भवति। संहिते इव ऊरु यस्या एव नहि, संहिते ऊरु यस्याः, शफे ऊरु यस्याः, लक्षणे ऊरु यस्याः, वामे ऊरु यस्याः एव रूपेण विग्रह करणीयः। संहिते इव ऊरु यस्याः, शफे इव ऊरु यस्याः, लक्षणे इव ऊरु यस्याः, वामे इव ऊरु यस्याः एवं यदा उपमार्थः भवति तत्र एतस्य सूत्रस्य प्रवृत्तिर्न भवति। अतः अत्र एवं भूतः यत्र बहुव्रीः समः समासः तादृशसमस्तात् शब्दात् अनपौम्यार्थे अविद्यमानात् ऊरु इत्युत्तरपदान्तात् प्रातिपदिकात् अत्र ऊङ् प्रत्ययः भवति। संहितसहाभ्यां चेति वक्तव्यम्, अत्र संहितस इति उभयोः शब्दयोः अत्र ग्रहणं भवति, अर्थात् सहित इति शब्दस्य ग्रहणं भवति, स इति शब्दस्य, तेन सहितोरुः सहोरुः इति उभयस्य अत्र सिद्धिः भवति। संहितोरु इति पूर्वं कथितः वर्तते, तेन संहित सहित सः इति शब्दत्रयस्य अत्र ग्रहणं भवति इति वार्तिकारस्य कथनं वर्तते।
एवं एतस्मिन् सूत्रे व्याख्यानमस्ति, एतस्मिन् सूत्रे व्याख्यानं कैयट् दृष्ट्या वर्तते। अधुना तत्र महाभाष्यकारदृष्ट्या कीदृशः विचारः तदुच्यते। अत्र भाष्यकारः केवलम् एतदेव व्याख्याति यत् सहित सहाभ्यां चेति वक्तव्यम्। सहितोरु सहोरु अर्थात् संहित शप लक्षण वाम इति यदा आदौ भवन्ति, उरु इति शब्दः अन्ते भवति, एवं भूतः यः शब्दः अनौपमेय विद्यमानः तेन तेभ्यः प्रातिपदिकेभ्यः स्त्रियां वर्तमानेभ्यः पुङ् प्रत्ययः भवति, तेन संहितोरुः शपोरुः लक्षणोरुः वामोरुः इति भवति। किन्तु अत्र संहित इति शब्दवत् सहित स इति शब्दस्यापि ग्रहणं भवति पूर्वदत्तेन, तेन सहितोरुः सहितोरुः सहोरुः इति रूपद्यस्यापि सिद्धिर्भवति इति कथनस्य आशयः। सहौ ऊरु यस्याः स इति, स इति शब्दः अत्र विद्यमानार्थे कथितः वर्तते, तेन विद्यमानौ ऊरु यस्याः स सहोरुः इति तस्य तात्पर्यं भवति इति कैयटः कथयति। अग्रे तत्त्वसूत्रं वर्तते कद्रुकमण्डलोश्छन्दसि, कद्रुकमण्डलोश्छन्दसि इति सूत्र विषये अत्र काशिकाकारः कथयति कद्रुशब्दात् कमण्डलुशब्दाच्च छन्दसि विषये स्त्रियाम् उङ् प्रत्ययोः, कद्रुश्च वै सुपर्णि इति अत्र मन्त्रः वर्तते। मासकमण्डलूं शूद्राय दद्यात् एवं भूतः तत्र वेदे कद्रु इति शब्दः कमण्डलु इति शब्दः वर्तते। छन्दसि विषये अत्र ऊङ् प्रत्ययः भवति अप्राणित्वे, तेन कद्रुः कमण्डलुः इति रूपं सिद्ध्यते। छन्दसि इति किं कद्रुः कमण्डलुः, अत्र लोके केवलं कद्रुः इति शब्दः कमण्डलुः इति शब्दः उकारान्तः एव भवति, स्त्री तत्र ऊङ् प्रत्ययान्तः भवति। एवं गुग्गुल मधु जत् उत्पत्तियालुरामिति वक्तव्यम्, अर्थात् गुग्गुल मधु जत् उत्पत्तियालु एवं भूतेभ्यः शब्देभ्यः अपि ऊङ् प्रत्ययः न भवति, तेन गुग्गुलुः मधुः जतुः प्रतियालुः इति शब्दः सिद्ध्यते। इत्थम् एतस्य सूत्रस्य विषये काशिकाग्रन्थे व्याख्यानं वर्तते। भाष्यकारः अत्रापि केवलं तथैव विदधाति, अत्यलमिदमुच्यते कद्रुकमण्डलोरिति, अर्थात् कद्रुकमण्डलु इति केवलं शब्दद्वयस्य कथनमत्र उचितं नास्ति। एतस्मिन् विषये अन्येपि शब्दः योजनीयः, केचते तत्र उच्यते अत्र भाष्यकारेण गुग्गुलु मधु जतु पतयालु एते शब्दानामपि उङ् प्रत्ययान्तत्वेन अत्र व्यवहारः करणीयः। तेन कद्रुशब्दात् कमण्डलुशब्दात् गुग्गुलुशब्दात् मधुशब्दात् जतुशब्दात् पतयालुशब्दात् एतेभ्यः अपि शब्देभ्यः सर्वेभ्यः अत्र स्त्रियां वर्तमानेभ्यः पुङ् प्रत्ययो तेन कद्रुः कमण्डलुः गुग्गुलुः मधुः जतिया जतुः पतयालुः एते शब्दाः छन्दसि निपात्यन्ते, छन्दसि विषये भवति इति तात्पर्यम्। इत्थम् एतस्मिन् सूत्रे भाष्ये व्याख्यानं वर्तते। अग्रे सूत्रं वर्तते यङश्चाप् इति सूत्रं, चाप् प्रत्ययस्य विधानं करोति, यतोहि तत्र स्त्रीप्रत्ययविषये अत्र टाप् चाप् डाप् इति प्रत्ययः एते प्रत्ययाः, अथ च गीप् गीस् गीन् ऊङ् ति प्रत्ययः एते प्रत्ययाः अत्र विधीयन्ते। अश्वप्रत्ययस्यापि विधानं भवति, किन्तु अश्वप्रत्ययान्तः शब्दः स स्वतन्त्रतया प्रयुक्तः न भवति, तत्रापि शित्वा निगीश कृते गार्गाणि इत्येवं तेषां प्रयोगः भवति इति सिद्धान्तः वर्तते। अत्र यङश्चापि इति सूत्रविषये काशिकाकारः कथयति
यंगंतात् प्रातिपदिकात् स्त्रियां चाप प्रत्यय भवति यंगः शंगश्च सामान्य ग्रहणमेतत् आम्बश्च सौवीर्या कौसल्या शंकारिष गंध्या वाराह्या वालाख्या शाच्च यंयः शात्परूपिये तदंतात् चाप वक्तव्यः शार्कराक्षात् पौतिभाष्या गौकक्ष उत्तर सूत्रे चकारानुक्त समुच्चय अर्थात तेन वा भविष्यति एवं काशिका ग्रंथे व्याख्यान वर्तते। तात्पर्य किमस्ति? एतस्य व्याख्यानस्य उच्यते तावत् एवं भूतः प्रातिपदिकः यः यङ् प्रत्ययान्तः वर्तते तस्मात् यङ् प्रत्यय यङन्तात् प्रातिपदिकात् स्त्रियां वर्तमानात् चाप प्रत्ययः भवति। अत्र यंग इत्यनेन कस्य ग्रहणं भवति? यतो हि यंग इति प्रत्ययः स्वतंत्रतया वर्तते सच अनन्तरं यगं तत्र स्नाद्यान्ता धात्वा इति सूत्रेण तस्य धातुसंज्ञा भवति। धातुत्वात् तत्र चापादयः प्रत्ययः न भवितुम् अर्हन्ति, अतः यंग इत्यनेन कस्य ग्रहणम् इति प्रश्नः। तत्र काशिकाकारः वदति यंग इत्यनेन यंग इति प्रत्ययः श्यंग इति प्रत्ययः अनयोः सामान्येन ग्रहणं यथा अम्बष्ठ इति शब्दः वर्तते। तो अम्बष्ठादिभ्यो पत्यर्थ वृद्धेत कोसला जादा झ्यंग इस सूत्रेण यंग प्रत्ययः भवति तेन अत्र अम्बष्ठ शब्दः अत्र अम्बष्ठ्य इति भवति सूत्र अत्र यंग इति प्रत्यय एवं सुवीर इति शब्दात् कुशल इति शब्दात् अत्रापि वृद्धेत कोशल जादा झ्यंग इति सूत्रण यंग प्रत्यय भवति तेन सुवीरस्य अम्बष्ठस्य अपत्यं भवान् अम्बष्ठस्य अपत्या अपत्यं स्त्री अम्बष्ठ सुवीरस्य अपत्यं स्त्री सौवीर्या कोशलस्य अपत्या अपत्यं स्त्री कौशल्या इति रूपेण भवति। अत्र त्रिषु स्थलेषु वृद्धेत् कोसला जादा यंग सूत्रेण अत्र यंग प्रत्यय आदिवृद्धौ कृते सति सौधिकारे स्वाधिकारे सति अनेन सूत्रेण चाप प्रत्यय अनुबन्धरूपे सवर्ण दीर्घे च कृते सति अम्यश्चा सौवीर्या कौसल्या इति रूपेषति। श्यंग प्रत्ययान् तत्र कारिष गन्ध्या वाराह्या वा बालाख्या इति अत्र कारिषगंध्य इत्यत्र वाराह्य इत्यत्र बालाख्य इत्यत्र अत्र शंग प्रत्ययः वर्तते। शंग प्रत्ययान्तत्वात् तत्र स्त्रीत्ववीक्षायाम् अत्र चाप प्रत्ययः भवति तेन चाप प्रत्यय कृते सति कारिषगंध्य वाराह्य बालाख्य एतानि रूपाणि भवन्ति। अत्र विषये काशिककारः कथयति शाच यः शात परोपि य तदंतात् चाप वक्तव्य शकारात् परः यः य एवं भूता भवति तत्रापि तत्र चाप कथनीयः भवति यथा शार्कराक्षा पौतिमाशा गौकक्षा एतेषु स्थलेषु। यतो हि अत्र किं भवति एतेषु स्थलेषु अत्र सार्गराक्ष एतेषु स्थलेषु अत्र सार्गराक्ष इत्यत्र शकारात् परः अत्र ये प्रत्ययः वर्तते एवं पौतिमाश इत्यत्रापि शकारात् परः ये भवति एवमेव गौकक्षा इत्यत्रापि फलतः अत्र सर्वत्र यंगश्चाप इति सूत्रेण अत्र चाप प्रत्यय कृते सति शार्कराक्षा पौतिमाशा गौकक्षा इति भवति। उत्तरसूत्रे चकारः अनुक्तसमुच्चयार्थः भवति तेन वा भविष्यति अथवा तत्र उत्तरसूत्रे चकारः अनुक्तसमुच्चयार्थः भवति अनुक्तसमुच्चयार्थत्वात् अत्र
सह प्रत्यय विधीयते एवं रूपेण व्याख्यानं तत्र जातं वर्तते। पश्यामस्तावत् काशिका ग्रंथे ओ नारायण तत्र महाभाष्य ग्रंथे कीदृशं व्याख्यानम् एतस्य सूत्रस्य विषये भवति। अत्र भाष्यकारः तत्र शाच ययश्चाप इति पूर्वं व्याख्यानम् शाच ययश्चाप वक्तव्य शार्कराच्या पौतिमाश्या तत्रापि अयम् अर्थः बहुकक्ष शब्दः क्रौड्यादिषु पठ्यते स न पठितव्यो भविष्यत्रा तस्य पाठकस्य यदि न पठते गौ कक्षी पुत्र इति संप्रसारण कथम प्राप्नोति पृष्ठा भवति तदा उच्यते इष्टमेव इति संग्रहितं गौ कक्षा पुत्र इत्येव भवितव्यम् न तत्र गौ कक्षी पुत्र इति भवितव्यम् तत्र कारणं भवति किमर्थम् इत्थम् उच्यते भवता उच्यते एवं हि सौनागाः पठन्ति सौनागाः हि आचार्यः ते कथयन्ति शङ्गः सम्प्रसारणे गौकक्षायाः प्रतिषेधः शङ्गः सम्प्रसारणविषये गौकक्षायाः तत्र प्रतिषेधः करणीयः तेन गौकक्ष इति शब्दः भवति गौकक्षी इति शब्दः गौकक्षी इति शब्दः भवति यतः सम्प्रसारणं प्रवर्तते एवं रूपेण अत्र गर्गादिभ्यो ञ इति सूत्रेण अत्र ञ प्रत्ययान्तः गौकक्ष्य इति शब्दः वर्तते तेन गौकक्ष्यापुत्रः इत्येव स्यात् गौकक्ष्यपुत्रः इति न स्यात् इति भाष्यकारस्य आशयः। अग्रे सूत्रं वर्तते आवट्याच्य आवट्याच्य इति सूत्रविषये काशिकाकारः तावत् व्याख्याति यत् अवट् शब्दः गर्गादिगणे पठितः तेन गर्गादिभ्यो ञ इति सूत्रेण अत्र ञ प्रत्ययः भवति तस्माद् यै कृते गीष प्राप्ते अत्र गीष गीष प्रत्ययस्य प्राप्ति आसीत् तद्वादनार्थम् आवट्याच्य इति सूत्रं वर्तते आवट्याच्य स्त्रियां चाबक प्रत्ययो भवति आवट्य शब्दात् अत्र अवट शब्दात् गर्गादिभिः ञ प्रत्ययादिभिः आवट्य इति शब्दः भवति यद्यपि अत्र ङि प्रत्ययस्य प्राप्तिर्भवति तत्प्रवाद्य आवट्याच् इति सूत्रेण अत्र चाप प्रत्यये कृते सति आवट्या इति शब्दं भवति प्राचामश्फ एव सर्वत्र ग्रहणात् तत्र आवट्यायिनी इति तत्र स्वरूपं भवति इत्थम् एतत् सूत्रस्य विषये व्याख्यानं काशिकाग्रन्थे वर्तते। भाष्यकार अत्र वैशद्येन एतत् सूत्रं व्याख्यानं कथयति स अन उपधा लोपिन ऊधसो ङीष पूर्व प्रतिषिद्धम् अन उपधा लोपिनो न तरस्याम इत्येतस्मात् ऊधसः ङीष प्रत्ययः भवति पूर्व प्रतिषेधे तो अन उपधा लोपिनः न तरस्याम इत्यस्य अवकाशः भवति बहुरागी बहुतक्षणी इत्यत्र भवति तेन अत्र ङीष प्रत्ययस्य बहुरागे भवति बहुतक्षणी भवति उदशब्दात् तत्र ङीष प्रत्ययः भवति तस्य अवकाशः वर्तते तत्र विभाषा ङीष यदा न ङीष ङीष स यदा न ङीप अत्र अवकाशः भवति ङीप प्रसंगे उभयं प्राप्नोति उदसा ङीष भवति पूर्वप्रतिषेधेन स तर्हि तत्र पूर्वप्रतिषेधः वक्तव्यः न वा वक्तव्यः किं करणीयम् भाष्यकारः कथयति न वक्तव्यः अनुधा लोपनोत्तरस्याम् ऊधसोङीष इत्येतत् अनुवर्तिष्यते अत्र अनयोः अनुवर्तिर्स्यात् तेन किं भवति अत्र आवट्याद्यष्फश्चापः आवट्यात् अर्थात् आवट्यशब्दात् यत्र ञप्रत्ययः यत्र अष्फप्रत्ययः उभयत्र चाप् प्रत्ययः भवति ञप्रत्ययं प्रवाद्य प्रत्ययम् अप्रवाद्य पूर्वप्रतिषेध आवट्याद् ययश्चापोऽवकाशः उदीचाम् आवट्या इति तस्य अवकाशः भवति एवम् अश्वाप्रत्ययस्य अवकाशः भवति अन्यानि ययन्तानि शब्द तत्र प्रातिपदिकं यथा गार्ग्याणि वात्स्यानि तत्र वर्तते एवं रूपेण अत्र व्याख्यानं जातम् अग्रे तत्र उच्यते आवट्य ग्रहणेन नार्थः
आवर्ती शब्द से ग्रहण से प्रयोजन नास्ति। कथम यया स्पश्चाप इत्येव सूत्रम से तेरे कार्य महोत्तमः इदमपि सिद्धं भवतु शारक राक्षायणी भवति माप्यायणी अनेवपि सिद्धि स्यात् अनेरि एवं यह ग्रहणेन अपि नार्थः यह इत्यस्य अपि ग्रहण से आवश्यकता न भवति पश्चाप इत्येव सूत्रम स्यात् गोकक्ष शब्द गोपक्षादिषु एवं अत्र तादृश विचार विहितः। अग्रे तत्र उच्यते तत्र हि वक्तव्यम् उच्यते न वक्तव्यम् एवं वक्ष्यामि प्राचाम श्वः तद्धिता सर्वत्र अत्र सर्वत्र इत्यनेन कस्य ग्रहणं को सर्वत्र यत्र श्वाश्चन्यश्च प्राप्नोति यत्र श्वः इति प्रत्ययः प्राप्नोति अन्यः प्रत्ययः प्राप्नोति अश्व एव तत्र भवति इति तत्र समाहितं भाष्यकारेण ततो लोहित लोहितादिक तंतेभ्यो सर्वत्र अत्र स्यात् को सर्वत्र प्राचाम उदीचाम च प्राचाम मतेपि उदीचाम मते सर्वत्र श्वः प्रत्ययः भवति एवम् अत्र भाष्यकारेण एतादृशं व्याख्यान एतादृशं व्याख्यातम् एवं रूपेण तत्र व्याख्यानं संजातम् एतेषां सूत्राणाम् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं। जयतु।